हरिः ओम् प्रजापतिरस्वमेधमसृजत सोऽस्मा सृष्टोपाक्रामत् तमष्टादशिभिरनुप्रायुन्त तमाप्नोत् तमात्वाष्टादशिभिरवारुन्ध यदष्टादशि न आलभ्यन्ते यज्ञमेव तैरात्वा यजमानो वरुन्धे संवत्सरस्य वा एषा प्रतिमा यदष्टादशिनः द्वादशमासाः पञ्चर्तवः संवत्सरोऽष्टादशः यदष्टादशिन आलभ्यन्ते संवत्सरमेव तैरात्वा यजमानो वरुन्धे अग्निष्टेऽन्यान् पशूनुपाकरोति इतरेषु यूपेष्वष्टादशिनो जामित्वाय नव नवालभ्यन्ते सवीर्यत्वाय यदारण्यैः सर्गस्थापयेत् व्यवस्येताम् पिता पुत्रौ व्यध्वानक्रामेयुः विदुरङ्ग्रामयोर्ग्रामान्तौ स्याताम् ऋक्षीका पुरुषव्याघ्रा परिमोषिण आव्यादिनेस्तस्करारण्येष्वाजायेरन् तदाहुः अपसवो वायेते यदारण्याः यदारण्यैः सर्गस्थापयेत् क्षिप्रे यजमानमरण्यम् ऋतगम् हरेयुः अरण्यायतना ह्यारण्या पशव इति यत्पशून्नालभेत अनवरुद्धा अस्य पशव स्युः यत्पर्यग्निकृतानुसृजेत् यज्ञवेशसम् कुर्यात् यत्पशूनालभते तेनैव पशूनवरुन्धे यत्पर्यग्निकृतानुसृजत्ययज्ञवेशसाय अवरुद्धा अस्य पशवो भवन्ति न यज्ञवेशसम् भवति न यजमानमरण्यम् ऋतगम् हरन्ति ग्राम्यैः सर्गस्थापयति एते वै पशवः क्षेमो नाम संपिता पुत्रावस्यतः समध्वानक्रामन्ति समन्तिकम् ग्रामयोर्ग्रामान्तौ भवतः नक्षीका पुरुषव्याघ्रा परिमोषिण आव्यादिने स्तस्करारण्येष्वाजायन्ते प्रजापतिरकामयतो भो लोकाववरुन्धीयेति स एतानुभयान् पशून पश्यत् ग्राम्यागश्चारण्यागश्च तानालभत तैर्वै स उभौ लोकाववारुन्ध ग्राम्यैरेव पशुभिरिमम् लोकमवारुन्ध आरण्यैरमम् यद्ग्राम्यान् पशूनालभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः अनवरुद्धो वा एतस्य संवत्सर इत्याहुः य इतैतश्चातुर्मास्यानि संवत्सरम् प्रयुन्त इति एतावान्वै संवत्सरः यश्चातुर्मास्यानि यदेते चातुर्मास्या पशव आलभ्यन्ते प्रत्यक्षमेव तैः संवत्सरम् यजमानो वरुन्धे विवायेष प्रजया पशुभिरिध्यते यः संवत्सरम् प्रयुङ्क्ते संवत्सरः सुवर्गो लोकः सुवर्गम् तु लोकन्नापराध्नोति प्रजा वै पशव एकादशिनीः यदेत एकादशिना पशव आलभ्यन्ते साक्षादेव प्रजाम् पशून्यजमानो वरुन्धे प्रजापतिर्विराजमसृजत
सा सृष्टा स्वमेदम् प्राविशत् ताम् दशभिरनुप्रायुङ्क्त तामाप्नोति तामात्वा दशभिरवारुन्ध यद्दशिन आलभ्यन्ते विराजमेव तैरात्वा यजमानो वरुन्धे एकादशदशत आलभ्यन्ते एकादशाक्षरा त्रिष्टुप् त्रयिष्टुपापशवः पशूनेवा वरुन्धे वैश्वदेवो वा अश्वः नानादेवत्या पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपा पशवः बहुरूपा भवन्ति तस्माद् बहुरूपा पशवः समृद्ध्यै अस्मै वै लोकाय ग्राम्या पशव आलभ्यन्ते अमुष्मा आरण्याः यद्ग्राम्यान्वसूनालभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः उभयान्वसूनालभते ग्राम्यागश्चारण्यागश्च उभयोर्लोकयोरवरुध्यै उभयान्वसूनालभते ग्राम्यागश्चारण्यागश्च उभयस्यान्नाद्यस्यावरुध्यै उभयान्वसूनालभते ग्राम्यागश्चारण्यागश्च उभयेषाम् वसूनामवरुध्यै त्रयस्त्रयो भवन्ति त्रय इमे लोकाः येषाल्लोकानामाप्त्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् अस्मिन् लोके बहवः कामा इति यत्समानीभ्यो देवताभ्योऽन्येऽन्ये पशव आलभ्यन्ते अस्मिन्नेव तल्लोके कामान् ददाति तस्मादस्मिल्लोके बहवः कामाः त्रयाणाम् त्रयाणागुम् सह वपाजुहोति त्र्यावृतो वै देवाः त्र्यावृत इमे लोकाः येषाल्लोकानामाप्त्यै येषाल्लोकानाम् क्लृप्त्यै पर्यग्निकृतानारण्यानुसृजन्त्यहिगुंसायै युञ्जन्ति भ्रत्नमित्याह असौ वा आदित्यो भ्रत्नः आदित्यमेवास्मै युनक्ति अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति चलन्तमित्याह वायुर्वै चलन् वायुमेवास्मै युनक्ति परितस्तुष इत्याह इमे वै लोका परितस्तुषः इमे नैवास्मै लोकान्युनक्ति रोचन्ते रोचनादिवीत्याह नक्षत्राणि वै रोचनादिवि नक्षत्राण्येवास्मै रोचयति युञ्जन्त्यस्य काम्येत्याह कामानेवास्मै युनक्ति हरिविपक्षसेत्याह इमे वै हरिविपक्षसा इमा एवास्मै युनक्ति श्रोणादृष्णो नृवाहसेत्याह अहोरात्रे वै नृवाहसा अहोरात्रे एवास्मै युनक्ति एता एवास्मै देवता युनक्ति सुवर्गस्य लोकस्य समष्ट्यै केतुम् कृण्वन्न केतव इति ध्वजम् प्रतिमुञ्चति यस एवै नगुम् राज्ञाङ्गमयति जीमूतस्यैव भवति प्रतीकमित्याह यथा यजुरेवैतत्
yeta pandana savida purvya sayitya dvaryur yajamanam vajayatya vijityai parava yetasya yajna yeti yasya pasurupagrutun yatra vedya yeti yeta gustota letena patapunaraswama vartayasina yityaha vayurvai stota vayumevasya parastat dadatyavrityai yatha vaihamisho grihitasya skandati evam vayetadasvasya skandati yadasyopagritasya lomani siyante yadvaleshu kachana vayanti loma anyevasya tatsambharanti Burbhuvasuvariti prajapatya bhiravayanti prajapatyova asvaha svayaivainam devataya samardhayati bhuriti mahishi bhuvayiti vavata suvariti parivritti yeshan lokanam abhijityai hiranyaya kacha bhavanti Jyotirvai hiranyam rashtramasvamedaha jyotischaivasmai rashtrancha samichi dadadi sahasram bhavanti sahasra sammitas suvargo lokaha suvargasya lokasya vijityai apavayetasmatte jayindriyam pasavasri kramanti Yo swamete na yajate vasavasvan janduka yatrena chandase dimahishyabhyanakti tejo va ajyam tejo gayatri tejasaivasmai tejo varundhe rudrasvan jandutraishtube na chandase divavata Tejova ajyam indriyam drushtub tejasaivasma indriyam avarundhe adityasva anjantu jagate na chandase di parivritti tejova ajyam pasavo jagati tejasaivasmai pasuna varundhe patnayo bhyanjanti Sriyava yetad rupam yat patnayaha sriyameva smintad dadadi nasma teja indriyam vasava sri napakramanti lajin chajin yaso mama Ityadiriktamannamasvayopaharanti Prajamevarnadinkurvate Yedaddeva annamattaitadannamaddi prajapatayityah Prajayamevarnabhyandadade Yadinavajigrehet Agnipasurasidityavagravayet Abahaivajigrati Akrane vajikramairatya kramet vajidyauste prishtam prithivi satastamitya swamanumantrayate yeshan lokanam abhijityai samiddho anjan kritaram madhinamitya swasya priyo bhavanti sarupatvaya tejasava yesha brahma vachase navyajyate Yo swamethe na yajate Hota ja brahma ja brahmodhyam vajadaha Tejasa chaivainam brahma vachasena cha samardhayadaha Dakshinato brahma bhavati Dakshinata ayatano vai brahma Varghaspatyo vai brahma Brahma vachasamevasya dakshinato dadati Tasmat dakshinardo brahma vachasitalaha uttarato hota bhavati uttarata ayatano vai hota
Agneyo vai hota tejo va agnihi tejayeva asyo tarato dadati tasmaduttaro dhaste jasvitaraha yupam abhito babadaha yajamana devatyo vai yupaha yajamana meva tejasa jabrahma vachasena chasamardhayataha Kikgisvidasit purvacitti nityaha Dyaurvai vrishti purvacittihi Divameva vrishtima varundhe Kikgisvidasit brihatvaya ityaha Asvavai brihatvayaha Asvameva varundhe Kikgisvidasit pisangiletyaha Ratrirvai pisangila Rātrimeva varundhe kikgisvidāsi pilippiretyāha sīrvai pilippirā annādyameva varundhe kasvide kāki charatityāha asauvā adityaye kāki charati tejayeva varundhe kavusvidyāyate punarityāha Chandrama vai jayate punaha ayureva varundhe kikgisvidhimasya bheshajamityaha agnirvai himasya bheshajam brahma varchasameva varundhe kikgisvidavapanam mahadityaha ayam vai loka avapanam mahat Asmin neva loke pratitishtati prachyamitva paramantam prithivya ityaha vedirvai parontah prithivyaha vedimeva varundhe prachyamitva bhuvanasya nabhimityaha yajnya vai bhuvanasya nabhihi yajnyameva varundhe Prachyamitva Vrishno Asvasya Reta Yityaha Soma Vai Vrishno Asvasya Retaha Soma Pita Meva Varundhe Prachyami Vaja Paramam Yoma Yityaha Brahma Vai Vaja Paramam Yoma Brahma Vachasa Meva Varundhe Apavayetasmat pranakramanti yosvamedhena yajate pranayasvaha vyanayasvaheti samyapyamana ahudir juhoti prananevasmindadati nasmat prana apakramanti Avanti stavanti stavantu priyantva priyanam varishtamapyanam nidhinantva nidhipatikam avamahe vaso mametyaha apaivasmai tadnuvate ato duvantye vainam ato nyevasmai ikruvate Tripariyanti traya ime lokaha yebhya yevainam lokebhyo duvade Tripuna pariyanti shat sampadyante shatva rutavaha rutubire vainam duvade apavayete bhya pranakramanti ye yajnye punam tanmate Nava kripta pariyanti, nava vai purushe pranaha, prana nevatman dadate, naibhya prana apakramanti, ambe ambalyam vikaiti patni mudanayati, akvatai vainaham, subake kampilavasinityaha, tapaye vainam upanayati, Suvarge loke sambronvadhamityaha Suvargame vainam lokangamayati Ahamajaligarbhadamatvamajasi garbhadamityaha Prajavai pasavo garbaha
प्रजामेव पशूनात्मन् दत्ते देवाव अश्वमेधे पवमाने सुवर्गं लोकन्न प्राजानन् तमस्व प्राजानात् यत्सूचिभिरसि पदां कल्पयन्ति सुवर्गस्य लोकस्य प्रज्ञात्यै गायत्री तृष्टुजगतीत्याह यथा यजुरेवैतत् त्रय्यः सूच्यो भवन्ति अयस्मय्यो रजता हरिण्यः अस्य वै लोकस्य रूपमयस्मय्यः अन्तरिक्षस्य रजताः दिवो हरिण्यः दिशो वा अयस्मय्यः हवान्तरदिशा रजताः ऊर्ध्वा हरिण्यः दिश एवास्मै कल्पयति कस्वाश्चति कस्वाभिशास्तीत्याहाहिगुंसायै अपवाये तस्माच्चीराष्ट्रम् क्रामति यो स्वमेधेन यजते ऊर्ध्वा मेनामुच्रयदादित्याः शीर्वैराष्ट्रमस्वमेधः श्रियमेवास्मै राष्ट्रमूर्ध्वमुच्रयति वेणुभारम् गिरा विवेत्याः राष्ट्रम् वै भारः राष्ट्रमेवास्मै पर्यूहति अदा स्यामध्यमे ददामित्याह श्रीर्वै राष्ट्रस्य मध्यम् श्रियमेवावरुन्धे सीते वाते पुनन्निवेद्याः क्षेमो वै राष्ट्रस्य सीतो वातः क्षेममेवावरुन्धे यद्धरिणीयवमत्तीत्याह विड्वै हरिणी राष्ट्रम् यवः विशम् चैवास्मै राष्ट्रम् च समीची ददाति न पुष्टम् पशुमन्यत इत्याह तस्माद्राजा पशून्न पुष्यति शूद्राय दर्यजारा न पोषाय दनायतीत्याह तस्माद्वैषी पुत्रन्नाभिषिञ्चन्ते यं यकाशकुन्तिकेत्याह विद्वैषकुन्तिका राष्ट्रमस्वमेधः विषम् चैवास्मै राष्ट्रम् च समीची ददाति आहलमिति सर्पदीत्याह तस्माद्राष्ट्राय विषः सर्पन्ति आहतम् गवेपस इत्याह विद्वैगवः राष्ट्रम् वसः राष्ट्रमेव विश्याहन्ति तस्माद्राष्ट्रम् विसङ्गातुकम् माता च ते पिता च दैत्याः इयम् वै माता असौ पिता आभ्यामेवैनम् परिददाति अग्रम् वृक्षस्य रोहदैत्याः श्रीर्वै वृक्षस्याग्रम् श्रियमेवावरुन्धे प्रसुरामीरि ते पिता गवे मुष्टिमदगुंसयदित्याह विद्वै गवः राष्ट्रम् मुष्टिः राष्ट्रमेव विश्याहन्ति तस्माद्राष्ट्रम् विसङ्गातुकम् अपवायेतेभ्यः प्राणाक्रामन्ति ये यज्ञे पूतम् वदन्ति तदिग्राविण्णो अकारिषमिति सुरभिमति मृजम् वदन्ति प्राणा वै सुरभयः प्राणानेवात्मन् ददते नैभ्यः प्राणा अपक्रामन्ति आपो हृष्टामयो भुव इत्यर्भिर्मार्जयन्ते आपो वै सर्वा देवताः देवताभिरेवात्मानम् पवयन्ते प्रजापति प्रजा सृष्ट्वा प्रेणानुप्राविशत् ताभ्यः पुनः सम्भवितुम् नाशक्नोत् सोऽब्रवीत् रुद्रवदित्सः यो मेदः पुनः संवरदिति तम् देवाश्वमेधेनैव समफलन् ततो वैत आद्रुवन् योऽश्वमेधेन यजते प्रजापतिमेव संबलत्युत्नोति
पुरुषमालभते वैराजो वै पुरुषः विराजमेवालभते अतो अन्नं वै विराट् अन्नमेवावरुन्धे अश्वमालभते प्रजापत्यो वा अश्वः प्रजापतिमेवालभते अतो श्रीर्वा एकसपम् श्रियमेवावरुन्धे गामालभते यज्ञो वै गौः यज्ञमेवालभते अथो अन्नं वै गौः अन्नमेवावरुन्धे अजावी आलभते भूम्ने अतो पुष्टिर्वै भूमा पुष्टिमेवावरुन्धे पर्यग्निकृतम् पुरुषम् चारण्यागुस्तोत्सृतम् जघिगुंसायै उभौ वा एतौ पशु आलभ्येते यश्चाभमो यश्च परमः ते स्योभये यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिहुता भवन्ति नैनम् दंष्णवः पशवो यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिहुता हिगुंसन्ति यो स्वमेधेन यजते यौचैनमेवम् वेद प्रथमेन वा एष स्तोमेन राद्वा चतुष्टोमेन कृतेनायानामुत्तरे हन्ने एकविगुंसे प्रतिष्ठायाम् प्रतितिष्ठति एकविगुंसात् प्रतिष्ठाया ऋतूनन्वारोहति ऋतवो वै पृष्ठानि ऋतवः संवत्सरः ऋतुष्वेव संवत्सरे प्रतिष्ठाय देवता अभ्यारोहति सक्वरय पृष्ठम् भवन्त्यन्यदन्यच्छन्दः अन्येऽन्येवा एते पशव आलभ्यन्ते उदेव ग्राम्याः उदेवारण्याः अहरेव रूपेण समर्थयति अतो अन्न एवैष बलिक्रियते तदाहुः अपशवो वा एते यदजावयश्चारण्याश्च एते वै सर्वे पशवः यद्गव्या इति गव्यान् पशूनुत्तमे हन्ना लभते तेनैवोभयान् पशूनवरुन्धे प्राजापत्या भवन्ति अनभिजितस्याभिजित्यै सौरीर्नव श्वेतावसा अनुबन्ध्या भवन्ति अन्तत एव ब्रह्मवर्चसमवरुन्धे सोमाय स्वराज्ञेनो वाहावनड्वाहामिति द्वन्द्विनः पशूनालभते अहोरात्राणामभिजित्यै पशुभिर्वा एष वृध्यते यो स्वमेधेन यजते सकलम् कल्माषङ्किकि दीवम् विदीगयमिति त्वाष्टान् पशूनालभते पशुभिरेवात्मानगम् समर्थयति ऋतुभिर्वा एष वृध्यते यो स्वमेधेन यजते विसङ्गास्त्रयो वा सन्दायित्युतुपशूनालभते ऋतुभिरेवात्मानगुम् समर्थयति आवा एष पशुभ्यो वृच्यते यो स्वमेधेन यजते पर्यग्निकृता उत्सृजन्त्यनाम् व्रस्काय प्रजापतिरकामयत महानन्नादस्यामिति स एतावस्वमेदे महिमानावपश्यति तावगृह्णीत ततो वैद महानन्नादो भवति यः कामयेत महानन्नादस्यामिति स एतावस्वमेदे महिमानौ गृह्णीत महानेवान्नादो भवति यजमानदेवत्या वै वपा राजा महिमा यद्वपाम् महिम्न भयतः परियजति यजमानमेव राज्येन भयतः परिगृह्णाति पुरस्तात् स्वाहाकारा वा अन्ये देवाः उपरिष्टात् स्वाहाकारा अन्ये देवा एते स्व एव मेऽध्य उभये वरुध्यन्ते
यद्वपां महिम्नो भयदः पर्यजति तानेवो भयान् प्रीणाति वैश्वदेवो वाश्वः तञ्यत्प्राजापत्यं कुर्यात् या देवता अपि भागाः ता भागधेये न व्यर्थयेत् देवताभ्यः समदं दद्यात् स्तेगान्दग्गृष्ट्राभ्यां मण्डूकाञ्जम्ब्येभिरिति आज्यमवदानं कृत्वा प्रतिसंज्ञायमाहुतिर्जुहोति या एव देवता अपि भागाः ता भागधेयेन समर्थयति न देवताभ्यः समदं ददाति चतुर्दशैदाननुभागाञ्जुहोत्यनन्तरित्यै प्रयासाय स्वाहेति पञ्चदशम् पञ्चदश वा अर्धमासस्य रात्रयः अर्धमासः संवत्सराप्यते देवासुराः संयत्ता आसन् ते ब्रुवन्नग्नयस्विष्टकृतः अश्वस्य मेध्यस्य भयमुद्धारमुद्धरामकै अदैतानभिपवामेति ते रोहितमुदहरन्त ततो देवा अभवन् परासुराः यत्सृष्टकृभ्यो लोहितम् जुहोति भ्रातृव्याभिभूत्यै भवत्यात्मना परास्य भ्रातृव्यो भवति गोमृगकण्ठेन प्रथमामाहुतिम् जुहोति पशवो वै गोमृगः रुद्रोऽग्निःसृष्टकृत् रुद्रादेव पशूनन्तर्ददाति अतो यत्रैषाहुतिर्भूयते न तत्र रुद्रम् पशूनपि मन्यते अश्वसपेन द्वितीयामाहुतिम् जुहोति पशवो वायेकसपम् रुद्रोऽग्निःसृष्टकृत् रुद्रादेव पशूनन्तर्ददाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रः पशूनपि मन्यते अयस्मयेन कमण्डलुना तृतीया आहुतिम् जुहोत्यायास्यो वै प्रजाः रुद्रोऽग्निःसृष्टकृत् रुद्रादेव प्रजा अन्तर्ददाति अतो यत्रैषाहुतिर्हूयते न तत्र रुद्रप्रजा अभिमन्यते अश्वस्य वा आलब्धस्य मेधमुदक्रामत् तदश्वस्तोमीयमभवत् यदश्वस्तोमीयम् जुहोति स मेधमेवैनमालभते आज्येन जुहोति मेधो वा आज्यम् मेधोऽश्वस्तोमीयम् मेधेनैवास्मिन्मेधम् ददाति षट्रिकम् सदम् जुहोति षट्रिकम् सदक्षरा बृहति बार्हदा पशवः सा पशूनाम् मात्रा पशूनेव मात्रया समर्थयति ता यद्भूयसीर्वा कनीयसीर्वा जुहुयात् पशून्मात्रया व्यर्थयेत् षट्रिकम् सदम् जुहोति षट्रिकम् सदक्षरा बृहति बार्हता पशवः सा पशूनाम् मात्रा पशूनेव मात्रया समर्थयति अश्वस्तोमीयगम् हुत्वा द्विपदा जुहोति द्विपाद्वै पुरुषो द्विप्रतिष्ठः तदेनम् प्रतिष्ठया समर्थयति तदाहुः अश्वस्तोमीयम् पूर्वगम् होतव्याम् द्विपदा इति अश्वो वा अश्वस्तोमीयम् पुरुषो द्विपदाः अश्वस्तोमीयगम् हुत्वा द्विपदा जुहोति तस्माद्विपाञ्चतुष्पादमत्ति अतो द्विपद्येव चतुष्पद प्रतिष्ठापयति द्विपदा हुत्वा नान्यामुत्तरामाहुतिम् जुहुयात् यदन्यामुत्तरामाहुतिम् जुहुयात् प्रप्रतिष्ठायाश्च वेद
द्विपदा अन्ततो जुहोति प्रतिष्ठित्यै प्रजापतिरस्वमेधमसृजत सोऽस्मा सृष्टोपा आक्रामत् तञ्यज्ञक्रतुभिरन्वैश्चत् तञ्यज्ञक्रतुभिर्नान्वविन्दत् तमिष्टिभिरन्वैश्चत् तमिष्टिभिरन्वविन्दत् तदिष्टीनामिष्टित्वम् यः संवत्सरमिष्टिभिर्यजते अश्वमेव तदन्विष्यति सावित्र्यो भवन्ति इयं वै सविता यो वा अस्यान्नश्यति यो निलयते अस्यां वावतं विन्दन्ति न वा इमां कश्चनेत्याहुः तिर्यङ्नोर्ध्वोद्येतुमर्हतीति यत्सावित्र्यो भवन्ति सवितृप्रसूत एवैरमिच्छति ईश्वरो वा स्वप्रमुक्तः पराहां परावधं गन्तो यत्सायं धृतिर्जुहोति अश्वस्य यत्यै धृत्यै यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्यति यत्सायं धृतिर्जुहोति अश्वस्यैव यत्यै धृत्यै तस्मात् सायं प्रजाः क्षेम्या भवन्ति यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्यति तस्माद्दिवा नष्टैषयेति यत्प्रातरिष्टिभिर्यजते सायं धृतिर्जुहोति अहोरात्राभ्यामेवैरमन्विच्यति अतो अहोरात्राभ्यामेवास्मै योगक्षेमं कल्पयति अपवाये तस्मात् श्रीराष्ट्रं क्रामति यो स्वमेदेन यजते ब्राह्मणौ वीणा गातिनौ गायतः श्रिया वा एतद्रूपम् यद्वीणा श्रियमेवास्मिन् दद्धत्तः यथा खलु वै पुरुषश्रियमश्नुते वीणास्मै वाद्यते तदाहुः यदुभौ ब्राह्मणौ गायेताम् प्रभृगं सुगास्मा श्री स्यात् न वै ब्राह्मणे श्रीरमत इति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगं राजन्यः तदाहास्य ब्रह्मणा च क्षत्रेण चोभयतः श्रीः परिगृहीता भवति तदाहुः यदुभौ दिवा गायेताम् अपास्मात् राष्ट्रं क्रामेत् न वै ब्राह्मणे राष्ट्रगं रमत इति यदा खलु वै राजा कामयते अत ब्राह्मणं जिनाति दिवा ब्राह्मणो गायेत् नक्तगं राजन्यः ब्रह्मणो वैरूपमहः क्षत्रस्य रात्रिः तदाहास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रम् परिगृहीतम् भवति इत्ययजदा इत्यपजयति ब्राह्मणो गायेत् इष्टापूर्तम् वै ब्राह्मणस्य इष्टापूर्तेनैवै नगुंस समर्थयति इत्यजिना इत्ययुध्यता इत्यमुगुं सङ्ग्राममहन्निति राजन्यः युद्धम् वै राजन्यस्य युद्धेनैवै नगुंस समर्थयति अकृप्ता वा एतस्य तव इत्याहुः यो स्वमेदेन यजदयति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट् सम्पद्यन्ते षड्वा ऋतवः ऋतूनेवास्मै कल्पयतः ताभ्यागुं सग्रस्ताया अनो युक्ते च सते च ददाति सदा योः पुरुषः सतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति
sarveshu vayeshu lokeshu mrityavonmayattah tebhyo yadahutirna juhuyat loke lokayenam mrityurvindet mrityave svaha mrityave svahetya vipurvamahutirjuhoti lokalo loka deva mrityumavayajate nainam loke loke mrityurvindati yadamushmai svaha mushmai svahedi jukvatsan chakshita baham mrityum amrityam gurvita mrityave svahetye kasma yevaika anjuhuyat yekova amushmin loke mrityuh asanaya mrityureva tameva mushmin loke vayajate vrunahatya yai svahetya vabhruta ahutin jugoti vrunahatya meva vayajate tadahuh yadbrunahatya patriyata kasmahat yajnye vikriyadayiti amrutyurva anyam vrunahatya ya ityahuh vrunahatya vava mrutyuruti yadbrunahatya yai svahetya vabhruta ahutin jugoti mrutyumeva ahutya tatpayitva paripanam krutva vrunakne beshajam karoti yetagum havai mundiva audanyavah vrunahatya yai prayaschittim vidanchakara yohasyapi prajayam brahmanagam manti sarvasmai tasmai beshajam karoti jumbakaya svahetya vabhrutavuntamamahutim jugoti varuno vai jumbakah antatayeva varunamavayajate kalader viklidasya suklasya pingatasya murdanjuhoti yetadvai varunasya rupam rupenaiva varunamavayajate varuno vasvaha tandevataya vyadhayati yatprajapatyam karoti namo rajnye namo varunayetyaha varuno vasvaha svayaivainam devataya samardhayati namo svaya namah prajapataya ityaha prajapatyo vasvaha svayaivainam devataya samardhayati namo adhipataya ityaha dharmo va adhipatihi dharmameva varundhe adipatirasya adipatim makur adipatiraham prajanam bhuyasamityaha adipatimevairagam samananam karoti mandehi mayi dehityaha asishamevaitamasa aste upakritaya svahetyupakrite jugoti alabdaya svaheti niyukte jugoti hudaya svaheti hude jugoti yeshan lokanam abhijityai prava yesha yebhyo lokebhyascha vade yo svamedena yajate agneyamai indragramahasvinam tan vasuna labhate pratishtityai yada agneyo bhavati agnis sarva devataha devata eva varundhe brahma va agnihi kshatramindraha yadai indragno bhavati brahma kshatre eva varundhe yada asvino bhavati asishama varudhyai trayo bhavanti traya ime lokaha yeshveva lokeshu pratitishtati agnayekum homucheshta kapala iti dasahavishavishten nirvapati dasahakshara virad annam virad virajaivannadhyamavarundhe agnermanve pratamasya prachetasa iti yajyanu vakya bhavanti sarvatvaya
यद्यस्वमपदपद्विन्देत् आग्नेयमष्टाकपालम् निर्वपेत् सौम्यम् चरम् सावित्रमष्टाकपालम् यदा आग्नेयो भवति अग्निः सर्वा देवताः देवताभिरेवैनम् विषज्यति यत्सौम्यो भवति सोमो वा वोषधीनागुम् राजा याभ्य एवैनम् विन्दति ताभिरेवैनम् विषज्यति यत्सावित्र्यो भवति सवितृप्रसूत एवैनम् विषज्यति एताभिरेवैनम् देवताभिर्विषज्यति अगतो हैव भवति औष्णम् चरन्निर्वपेत् यदि श्रोणः स्यात् पूषा वै श्रौण्यस्य विषग् स एवैनम् विषज्यति अश्रोण हैव भवति रौद्रम् चरन्निर्वपेत् यदि महति देवताभिमन्येत एतद्देवत्यो वा अश्वः स्वयैवैनम् देवतया विषज्यति अगतो हैव भवति वैश्वानरम् द्वादशकपालम् निर्वपेन्मृगाघरे यदि नागच्छेत् इयम् वा अग्निर्वैश्वानरः इयमेवैनमर्चिभ्याम् परिरोदमानयति आहैव सुत्यमहर्गच्छति यद्यदीयात् अग्नयेगम् होमुचेष्टाकपालः सौर्यम् पयः वायव्य आज्यपाकः यजमानो वा स्वः अगुम्मसा वा एष गृहीतः यस्या स्वोमेधाय प्रोक्षितोद्येति यदगुम् होमुचे निर्वपति अगुम्मस एव तेन मुच्यते यजमानो वा स्वः रेतसा वा एष वृध्यते यस्या स्वोमेधाय प्रोक्षितोऽध्येति सौर्यगम् रेतः यत्सौर्यम् पयो भवति रेतसैवैनगुम् स समर्थयति यजमानो वा स्वः गर्भैर्वा एष वृध्यते यस्या स्वोमेधाय प्रोक्षितोऽध्येति वायव्या गर्भाः यद्वायव्य आज्यभागो भवति गर्भैरेवैनगुम् स समर्थयति अथो यस्यैषा स्वमेदे प्रायश्चित्ति क्रियते इष्ट्वावसीयान् भवति तदाहुः द्वादश ब्रह्मौधनान् सर्गस्थिते निर्वपेत् द्वादशभिर्वेष्टिभिर्यजेयेति यदिष्टिभिर्यजेत उपनामुकयेनम् यज्ञस्यात् पापी यागस्तु स्यात् आप्तानि वा एतस्य छन्दागुंसि ययी जानः तानि वयेतानि पुनः प्रयुञ्जेतेति सर्वा वै सर्गस्थिते यज्ञे वागाप्यते साप्ता भवति यातयाम्नि क्रूरीकृते बहि भवत्यरिष्कृता सा न पुनः प्रयुज्येत्याहुः द्वादशैव ब्रह्मौदनान् सर्गस्थिते निर्वपेत् प्रजापतिर्वावोदनः यज्ञप्रजापतिः उपनामुकयेनम् यज्ञो भवति न पापीयान् भवति द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सर एव प्रतितिष्ठति एष वै विभोर्नाम यज्ञः सर्वगम् ह वै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रभूर्नाम यज्ञः सर्वगम् ह वै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगम् ह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगम् ह वै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विदृतो नाम यज्ञः
sarvagam havai tatra vidrutam bhavati yatraitena yajnena yajante yesha vai vyavrutto nama yajnah sarvagam havai tatra vyavrutam bhavati yatraitena yajnena yajante yesha vai pratishtito nama yajnah sarvagam havai tatra pratishtitam bhavati yatraitena yajnena yajante yesha vai tejasvi nama yajnah sarvagam havai tatra tejasvi bhavati yatraitena yajnena yajante yesha vai brahma varchasi nama yajnah ahavai tatra brahmana brahma varchasi jayate yatraitena yajnena yajante yesha va adhivyadi nama yajnah ahavai tatra rajanyo divyadi jayate yatraitena yajnena yajante yesha vai dirgho nama yajnah dirghayushe havai tatra manushya bhavanti yatraitena yajnena yajante yesha vai klupto nama yajnah kalpate havai tatra prajabhyo yogakshemah yatraitena yajnena yajante tarpyena svagam samyapayanti yajnyo vai tarpyam yajnena ivainagam samardhayanti yamena samna aprastotanupatishtate yamalokame vainangamayati tarpye chaturkrati vase cha svagam samyapayanti yetadvai pasunagum rupam rupenaiva pasunavarundhe hiranyakasipu bhavati tejaso varudhyai rukmo bhavati suvargasya lokasya nukyatyai aswo bhavati prajapaderatyai asya vai lokasya rupam tarpyam antarikshasya krityadi vasaha divagam hiranyakasipu adityasya rukmaha prajapaderasvaha imameva lokam tarpyena apnoti antarikshaṁ krityadi vāsena divagam hiranyakasipuna adityagam rukmena asvenaiva medhyena prajapate sāyujyagam salokatam apnoti yetāsameva devatānāgum sāyujyam sāṣṭhitāgum samāna lokatam apnoti yosvamedena yajate yavujainamevam veda adityasyangirasya suvarge loke spardanda tengirasa adityebhyah amumadityam asvarga svedam bhutam dakshinamanayan te bruvan yanno neshta savaryo bhutiti tasmadasvagam savaryetyakvajanti tasmāt yajñe varodhiyate yat prajāpatirā labdho svo bhavati tasmāt asvo nāma yat svayadarurāsīt tasmāt arvā nāma yat sadyo vājān samajayate tasmāt vājī nāma yat asurānām lokānādatta tasmāt adityo nāma agnirva asvamedasya yonirāyatanam suryognir yonirāyatanam yadasvamede egnaucitya uttaravedimupavavadi yonimandamevainamāyatanavandam karodi yonimānāyatanavān bhavati ya evam veda prāṇāpānavvā yetau devānāam yadarkāsvamedhau prāṇāpānāveva varundhe ojobalam vai yetau devānāam yadarkāsvamedhau ojobalameva varundhe agnirva asvamedasya yonirāyatanam suryognir yonirāyatanam yadasvamede egnau chitya uttara vedin chinoti
तावर्कास्वमेधौ अर्कास्वमेधावेव वरुन्धे अथो अर्कास्वमेधयोरेव प्रतिष्ठति प्रजापतिं वै देवा पितरम् पशुं भूतं मेधाया लभन्त तमालभ्योपावसन् प्रातर्यष्टा आस्मह इति एकं वा एतद्देवानामः यः संवत्सरः तस्मादस्वपुरस्तात् संवत्सर आलभ्यते यत्प्रजापतिरालब्धो सो भवति तस्मादस्वः यत्सद्यो मेदो भवत् तस्मादस्वमेधः वेदुकोऽस्वमासुम् भवति य एवम् वेद यद्वैदत्प्रजापतिरालब्धोऽस्वो भवत् तस्मादस्व प्रजापते पशूनामनुरूपतमः आस्य पुत्रप्रतिरूपो जायते य एवम् वेद सर्वाणि भूतानि संवृत्या लभते स एनम् देवास्तेजसे ब्रह्मवर्चसाय भरन्ति योऽस्वमेधेन यजते यवुचैनमेवम् वेद एतद्वैतद्देवा एताम् देवताम् पशुम् भूतम् मेधाया लभन्त यज्ञमेव यज्ञेन यज्ञमयजन्त देवाः कामप्रम् यज्ञमकुर्वत ते मृतत्वमकामयन्त ते मृतत्वमगच्छन् योऽस्वमेधेन यजते देवानामेवायनेनैति प्राजापत्येनैव यज्ञेन यजते कामप्रेण अपुनर्मारमेव गच्छति एतस्य वै रूपेण पुरस्तात् प्राजापत्यमृषबन्तु परम् बहुरूपमालभते सर्वेभ्यः कामेभ्यः सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति योऽस्वमेधेन यजते यवुचैनमेवम् वेद यो वा अश्वस्य मेध्यस्य लोमनिवेद अश्वस्यैव मेध्यस्य लोमल्लोमम् जुहोति अहोरात्रेव अश्वस्य मेध्यस्य लोमनि यत्सायम् प्रातर्जुहोति अश्वस्यैव मेध्यस्य लोमल्लोमम् जुहोति एतदनुहृदिह स्म वै पुरा अश्वस्य मेध्यस्य लोमल्लोमम् जुह्वति यो वा अश्वस्य मेध्यस्य पदे वेद अश्वस्यैव मेध्यस्य पदे पदे जुहोति दर्शपूर्णमासौ वा अश्वस्य मेध्यस्य पदे यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेध्यस्य पदे पदे जुहोति एतदनुमृदिह स्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेध्यस्य विवर्तनम् वेद अश्वस्यैव मेध्यस्य विवर्तने जुहोति असौ वा आदित्योऽस्वः स आहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रम् जुहोति अश्वस्यैव मेध्यस्य विवर्तने जुहोति एतदनुहृदिह स्म वै पुरा अश्वस्य मेध्यस्य विवर्तने विवर्त